नमो भगवते वासुदेवाय सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः पुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानाम् नम्राणां सन्निधत्ते सततमभिपुरैसैरनभ्यर्थितानभिः अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं चक्रवाडी द्रुममभिलषति व्यर्थम् अर्थिव्रजोऽयम् सूर्यस्पर्धि किरीटमूर्ततिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रहसिदोल्लासं सुनासापुडं गण्ड्योदन्मकरापकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपडल श्रीवत्सदीप्रं भजे केयूराङ्गतकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गिद श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्गारिपङ्गेरुकां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवार्तिच्छिदम् पडन्तो नामानि प्रमदवरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरदकथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे चुरुचरणयुग्मं निद्ररसं भवक्षरेतप्राप्तो करमभिजते पूजनविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिक्राणे क्राणं श्रवणमविदे चारुचरिते श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकम् 76 उद्धवदूत्यम् गत्वा सान्दीपमणिमदचतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सकं मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृदं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगानादयन् पाञ्चजन्यं स्मृत्वा स्मृता पशुपसुदृशस्प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवश प्राहिणारोदवं तं किञ्जामुष्टै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिमविशनं गोकुलं प्राप्य सायं त्वद्वाताभि बहुसरमयामासनन्दं यशोदम् प्रातर्दृष्ट्वा मणिमयरथं शङ्गिता पङ्कजाक्षः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुः दृष्ट्वा चैनं त्वदुपमल सद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्युच्चतस्तानि तानि रुद्धालाभा कथमपि पुनर्गद्गदां वाचमूजुः सौजन्यादिन्निजपरभिधामाबल्यमविस्मरन्त्यक श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसदृशां हाहरेनादपायागाम् आश्लेषाणाम् अमृतबभुषो हन्दते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तकावा रासक्रीडा लुलितललितं विश्लषत्केतपाशं मन्दोद्भिन्नश्रमजलगणं शोलोभनीयं त्वदङ्गं कारुण्याब्दे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायर्विवशवचनै आकुला गोपिकास्ताः त्वत्सन्देशै प्रकृतिमनयत् सोदविज्ञानगर्भैः भूयस्ताभिर्मुदितमदिभिः त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरस्समनयत् कानि काचिद्वासराणि त्वत्प्रागानै सहितमनिशं सर्वदोगेककृत्यं त्वद्वातैव प्रसरदिमिदस्सैव चोत्स्वापलापाः चेषाप्रायस्त्वदनुकृतयत्त्वन्मयं सर्वमेवं दृष्ट्वा तत्रवमुखदहितं विस्मयादुद्धवोऽयं राधाया मे प्रियतमिदं मत्प्रियैवं ब्रवीति क्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इदं वादै अरमयदयं त्वत्प्रियामुत्पलाक्षीम् एषा निद्रागनुपगमनं केवलं कार्यभारात् विश्लेषे विस्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलदिनचिरात् सङ्गमो वाभियोगः तुल्यो व्यास्यत् निधि तव गिरा सोकरन्नो निर्व्यधास्ताम् एवं भक्तिः सकलभुवने नेक्षिदा न श्रुतावाः किं शास्त्रैकैकिमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्ट्वा गुरुपुरपदे पाहि माम् आमयौखात् श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। थैंक यू।